श्रीवायुस्तुतिः अधनकस्तुतिः पान्त्वस्मान् पुरुहूतवैरिबलवन्मातङ्गमाद्यद्घटा कुम्भोच्छाद्रिविपाटनाधिकपटु प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनखरा दारितारातिदूरा प्रत्वस्तत्वान्तशान्तप्रवितत्तममनसाभाविता भूरिभागैः लक्ष्मीकान्तसमन्ततोऽपि कलयन्नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतोपास्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्पुलिङ्गभसिता ब्रह्मे ससेक्रोत्कराः अथ वायुस्तुतिः श्रीमद्विष्णङ्घ्रिनिष्ठातिगुणगुरुतमश्रीमदानन्दा त्रैलोक्याचार्यपादोज्ज्वलजल जलसत्पां सवोऽस्मान् पुनन्तु वाचां यत्र प्रनेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्नाभद्रस्मितश्रीधवलितकुभाप्रेमभारम्बभारा उत्कण्ठाकुण्टकोलाहलजव विजिताजस्रसेवानुवृद्धा प्राज्ञात्मज्ञानधूतान्धतमस सुमनोमौलिरत्नावलीनाम् भक्त्युद्रेकावगाढप्रकटनसतटात्कारसङ्गृह्यमान प्रान्तप्राज्ञाघ्रिपीटोत्थितकनकरजः पिञ्जरारञ्जितासाः जन्माथिव्याद्युपाधिप्रतिहति गुणानाम् अग्र्यानामर्पकानां चिरमुदितचिदानन्दसन्दोहदानां एतेषामेष दोषप्रमुषितमनसां द्वेषिणां दूषकानां दैत्यानामार्तिमन्धेतमसि विदधतां संस्तवेनास्मि सः स्याविष्कर्तुकामं कलिमलकलुषेस्मिन् जने ज्ञानमार्गम् वन्द्यं चन्द्रेन्द्ररुद्रत्युमनिफणिवयोनायकाद्यैरिहाद्या मद्वाक्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारम् पातारं पारमेष्ट्यं पदमपविपदः प्राप्तुरापन्नपुंसाम् उद्यद्विद्युत्प्रचण्डां निजरुचिनिकरव्याप्तलोकावकाशो बिभ्रद्भीमो भुजेऽप्युदिति दिनकराभाङ्गदाड्यप्रकाण्डे वीर्योद्धार्यां गदाग्र्यामयमिह सुमतिं वायुदेवो विदत्यात् अध्यात्मज्ञाननीता यतिवरमहितो भूमिभूषामनिर्मे संसारोत्तापनित्योपशमदसदयस्नेहहा साम्बुपुरा प्रोद्यद्विद्यानवद्युतिमनिकिरणश्रेणि सम्पूरितासहा श्रीवत्साङ्कादिवासोचिततरसरलश्रीमदानन्दतीर्थ भूरि मे भूतिहेतुः मूर्धन्येषोञ्जलिर्मे दृढतरहमिहते बध्यते बन्धपाशा क्षेत्रे दात्रे सुखानां भजति भुवि भविष्यद्विधात्रे द्युभर्त्रे अत्यन्तं सन्ततं त्वं प्रदिशपदयुगे हन्तसन्तापभाजा मस्माकं भक्तिमेकाम् भगवत उत ते माधवस्याधवायोः सा भु ब्रोष्णाभि सुप्रभमभयनभो भूरि भवनमपि विभो भेदिबप्रे बभूवे येन ब्रूविभ्रमस्ते भ्रमयतु सुभ्रुशम्ब्रुवधुप्रतासान् भ्रान्तिर्भेदावभासस्त्विति भयमभिभूर्भोक्षतो मायि भिक्षुन् ये भुआवं भजं ते सुरमुखसुजनाराधितं ते तृतीयम् भासन्ते भासुरैस्ते सहचरचलितैश्चामरैश्चारुवेषाः वैकुण्ठे कण्ठलग्नस्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ताकुशभरसुलभाश्लेषमोदसान्द्रा आनन्दान् मन्द मन्दा ददति हि मरुतः कुन्द वर्ता मोदान् दधानां मृदुपदमुदितोद्गीतकैः सुन्दरीणां वृन्दैरावन्यमुक्तेन्द्वहि मौकुन्दे मन्दिरेऽस्मिन् अविरतमुदयन्मोदिनां देवदेवा उत्तत्पाच्युत्कटत्विप्रकटकटकटत्वानसङ्कटनोद्या विद्युत्फुडस्पुलिङ्गप्रकरविकरिणोत्पादिते बाधिताङ्गान् उद्गाढं पात्यमाना तमसि तत इतः किङ्करैः पङ्क्तिलेते पङ्क्तिग्राह्वाङ्गरिं नाग्लपयति हि भवद्वेषिनो विद्वदाद्या अस्मिन्नस्मद्गुरूणां हरिचरणचिरत्यानसन्मङ्गलानाम् युष्माकं पार्श्वभूमिं द्रुतरनरनिकस्वर्गिसेव्यां प्रपन्नः दास्ते स आस्तेऽधिभवमसुलभक्लेशनिर्मोकवस्ता प्रायानन्दं कथं चिन्नवसति सततं पञ्चकष्टेति कष्टे शुक्षामान् रुक्षरक्षोरदकरणकरक्षुन्नवीक्षोभिताक्षा नाम ज्ञानान्धकूपे मुका क्षुरमुखमुखैभिः पक्षिभिर्विक्षताङ्गान् पूया सृग्मुद्रविष्टाकृमिकुलकलिलै तक्ष नक्षिप्तशक्या जस्त्रव्रातार्थितां स्तद्विष उपजिषिते वज्रकल्पाजलूकाः मातर्मे मातरिष्वन् पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामीन् सर्वान्तरात्मन्न जर जर इतर्जन्म मृत्यामयानाम् गोविन्दे भक्तिं भवति च भवनन्नूर्जितां निर्मिता ताम् निर्व्याजां निश्चलां सद्गुणगणबृहतीं सरस्वतीमासुदेवा विष्णोरत्युत्तमद्वाद भक्तिं गरिष्ठाम् आश्लिष्टे श्रीधराभ्याममुमधा परिवारात्मना सेवकेषु यः सं धत्ते विरिञ्च स्वसनविहगपानन्तरुद्रीन्द्रपूर्वे स्वाध्यायं स्तारतम्यं स्फुटमवति सदा गुरुस्तम् तत्त्वज्ञान्मुक्तिभाजः सुख इसि हि गुरो दाधत्से दाधत्सेमिस्रबुद्धिं श्रिधिवनिरय भूगोचरान्नित्यबद्धान् तामिश्रान्धादिकाक्ये तमसि सुबहुलं विष्णो राज्ञाभिरिक्तं श्रुतिशतमितिहासादि चाकर्णयामः वन्देऽहं तं हनुमानिति महिता महापौरुषो बाहुशाली ख्यातस्ते ग्र्योऽवतारः सहित इह बहु ब्रह्मचर्यादिधर्मैः सस्नेहानां सहस्वानहरहरहितं हर हितं निर्दहं देहभाजाम् अंहोमोहापहो यः सृहयति महतिं भक्तिमत्यापि रामे प्राक्प्रपञ्चाशत्सहस्रैर्ववहितमहितं योजनैः पर्वतं त्वम् यावत् सञ्जीवनाद्यौषधनिधिमधिकप्राणलङ्कामनैषिः आद्राक्षीदुत्पतं तं तत उत गिरिमुत्पाटयन्तं गृहीत्वा यान्तं के प्रणतमपि तदैकक्षने त्वां हि लोकः क्षिप्ताः पश्चात्सल्सलीलं शतमतुलमते योजनानां समुच्चा स्तावद्विस्तारवंश्चाप्युपलव इव व्यग्रबुद्ध्या त्वयातः स्वस्थानस्थितातिस्थिरशकलशिलाजालसंश्लेषनष्ट छेदाङ्कः प्रागिवा भूत्कपिवरवपुषस्ते नमः कौसलाया दृष्ट्वा दुष्टादिपौरः स्फुटितकनकसत्वर्मगृष्टास्ति कूटम् निष्पिष्टं हाटकाद्रिप्रकटतटतटाकातिसङ्को भूत। ये टनपटुर्मुष्टिरिष्टं प्रदेष्टुम् किं नेष्टेमेषापदकटकतटित्कोटिभ्रामृष्टकाष्ठः देव्यादेशप्रणीतिद्रुहिणहरवरावध्यरक्षो विघातस्त्या सेवोऽध्यर्थयार्द्रहा सः भुजमकरो द्रामनामा मुकुन्दः दुष्प्रापे पारमेष्ट्ये करतलमतुलं मूर्तिविन्यस्य धन्यम् तन्वन् भूयः प्रभूतप्रणयविकसिताब्जे क्षणस्त्वेक्षमानः जज्ञे निघ्नेन विघ्नो बहुलबलपकत्वं सनाद्येन शोचा विप्रानुक्रोशपाशैरसु विधृतिसुकस्त्यैकचक्राजनानां तस्मै ते देव कुर्मः कुरुकुलपतये कर्मणा च प्रणामान् किर्मीरं दुर्मतीनां प्रथममधयो नर्मणा निर्ममाधा निर्कृत्नन्नत्ययत्नं विजरवरजरासन्धकायास्ति युद्धेत्वं युद्धे त्वं स्वत्वरेवापशुमि वदमयन् विष्णुपक्षद्बिडीशम् यावत्प्रत्यक्षभूतं निखिलमकभुजं तर्पयामासिथासौ तावत्यायोजितृक्त्या किमु वद भगवन् तवरणमरिहन्नुद्गदोत्तामबाहोः बह्वक्षौहिन्यनीकक्षपनसु निपुनं यस्य सर्वोत्तमस्या शुश्रूशार्दं च संवक्तुमानन्दतीर्था श्रीमन्नामन्थमर्थस्त्वमपि हि युवयोः पादपद्मं प्रपद्ये द्रुह्यन्तीं हृद्रुहं मां द्रुतमनिलबला द्रावयन्तीमविद्या निद्रां विद्राव्यसद्यो रचनपटुमथापाद्यविद्या समुद्रा वार्तेवी सा सुविद्या द्रविनदविदिता द्रौपदी रुद्रपत्न्या दुद्रिक्ताद्रागभद्राद्रहयतु दयिता पूर्वभीमाग्नयाते याभ्यां शुश्रूषु कुरुकुलजनने कुरुकुलजननेक्षत्रविप्रोदिताभ्यां ब्रह्माभ्यां बृंहिताभ्यां चितसुखवपुषा कृष्णनामास्पदाभ्याम् निर्पेदाभ्यां विशेषाद्विवचनविषयाभ्याममुभ्यामुभ्यां तुभ्यं च क्षेमदेभ्यः शिरिसि च विलसल्लोचनेभ्यो नमस्ते गच्छन् पदि स हनुमत्पुच्छ भीमः प्रोद्धर्तुं नासकत्स त्वमुरुषवपुषाभीषयामासचेति पूर्णज्ञानौ जसोस्ते गुरुतमवपुषः श्रीमदानन्दतीर्था क्रीडा मात्रं तदेतत्प्रमददसुधियां मोहकत्वेश मोहकत्वेशभाजाम। बह्वी कोटीरटीकः का, कुटलकटुमतीनुत्कटाटोपकोपान् द्राक्षत्वं सत्वरत्वाचरणदगदया बोधयामासिधारीन् उन्मध्या तद्यमिद्यावचनवचनानुत्पधस्तांस्तदान्यान् प्रायच्च स्वप्रियायै प्रियतमकुसुमं प्राण तस्मै नमस्ते देहादुत्क्रामितानामधिपतिरसतामक्रमाद्वक्रबुद्धिः क्रुद्धः क्रोधैकवस्यः क्रिमिरिवनिमान् निष्क्रियार्थम् चक्रे भूचक्रमेत्यक्रकचमिवसतां चेतसः कश्च शस्त्रं दुस्तर्घं चक्रपाणेर्गुणगणविरहं जीवतां चाधिकृत्या तद्धुत्प्रेक्षानुसारात्कतिपयपुनरैरादृतोऽन्यैर्विसृष्ट ब्रह्माहं निर्गुणोऽहं वितदमिदमिति ह्येषपाषण्डवादः तद्युक्त्याभासजालप्रसरविशतरुद्धाः दक्षप्रमाणा ज्वालामालाधराग्निः पवनविजयतीतिवतारस्मृतीयः आक्रोशन्तो निरासा भयभर विवशस्पासयाश्चिन्नदर्भा पाशन्तो देश नाशस्विति बतकुधियां नाशमासा श्लीलशीला वितथस

सर्वज्ञः सर्वशक्ति सकलगुणगना पूर्णरूपप्रगल्पः स्वच्छ स्वच्छन्दमृत्युः सुकयसि सुजनं देव किञ्चित्रमत्राता यस्य त्रिधामा जगदुतवसगं किङ्कर शङ्करात्याः उद्यन्मन्दस्मितश्रीमृदुमधुमधुराला पपपीयुषरा पुरा सेकोपसन्ता सुन्दरं सन्दुहदिह महदानन्दमानन्दतीर्था श्रीमद्वक्त्रेन्दुबिम्बं दुरतनुदुदितं नित्यदाहं कदा नु प्राचीनाचीर्णपुण्योच्छयतु चतुरतराचारतश्चारु चित्ता नत्युच्छां रोचयन्तीं श्रुतिचितवचनां श्रावकांश्चोद्यचुच्छून् व्याख्यामुत्खातदुःखां चिरमुचितमहाचार्यचिन्तारतांस्ते चित्रां सच्छास्त्रकर्ताश्चरणपरिचरां श्रावयास्मांश्च किञ्चित् पीठेरत्नोकपकृप्तेरुचिररुचिमनिज्योतिषासन्निषन्नम् ब्रह्माणां भाविनं त्वां ज्वलति निजपदे वैदिकाध्याहि विद्याः सेवन्ते मूर्तिमत्याः सुचरितचरितं भाति गन्धर्वगीतं प्रत्येकं देवसंस्कृतिः भगवन्नर्तितत्योऽवधूषु सानुक्रोधैरजस्रं जनिमृतिनिरयात्युर्मिमालाविदेस्मिन् संसाराब्धौ निमग्नान् शरणमशरणानिच्छतो वीक्ष्णजन्तु युष्माभिः प्रार्थितः सञ्चलनिधिशयनः सत्यवत्या महर्षे रक्तश्चिन्मात्रमूर्तिग्न खलु भगतः प्राकृतो जातु देहः अस्तव्यस्तं समस्तश्रुतिगतमधमैरत्नपूगं यथाथैरर्थं लोकोपकृत्यैर्गुणगणनिलयैः सूत्रयामास कृष्णम्